आप्यायस्व समेतु ते विश्वतः सोमवुष्णियम् भवावाजस्य संगथे। ॐ दधिक्रावुन्नाकारिषम् जिष्णोरस्वस्य वाजिनः सुरभिनो मुखाकरत्रणायोगुं शिलारिषत्। ॐ मधुवातारुदागते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्तोषधीः। नमोऽस्त्वनन्दाय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। ॐ चरणं पवित्रं विततं पुराणं येन पूतस्थलति दुष्कृतानि तेन पवित्रेण शुद्धेन पूतादिपाप्मानपरातिं तरेम। ॐ अस्मद्गुरुभ्यो नमः। दिव्यश्रीचन्दनं समर्पयामि। ॐ गन्धद्वारान् दुराधर्षान् नित्यपुष्टान् करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपक्वये श्रियम्। ॐ अस्मद्गुरुभ्यो नमः। पुष्पैः पूजयामि। ॐ अस्मद्गुरुभ्यो नमः। ॐ अस्मत्परमगुरुभ्यो नमः। ॐ अस्मत्सर्वगुरुभ्यो नमः। ॐ श्रीमते रामानुजाय नमः। ॐ श्रीपराङ्कुशदासाय नमः। ॐ श्रीमत्यामुनमुनये नमः। ॐ श्रीराममिश्राय नमः। ॐ श्रीपुण्डरीकाक्षाय नमः। ॐ श्रीमन्नाथमुनये नमः। ॐ श्रीमते शठगोपाय नमः। ॐ श्रीमते विश्वक्सेनाय नमः। ॐ श्रियै नमः। ॐ श्रीधराय नमः। ॐ श्रीमन्नारायणाचार्यस्वामिने नमः। ॐ यतिशिखामणये नमः। ॐ विशिष्टाद्वैतसिद्धान्तप्रचारकसभापतये नमः। ॐ श्रीमते नमः। ॐ उभयवेदान्ततत्त्वग्रहणपारकाय नमः। ॐ श्रीवैष्णवकुलोद्भूताय नमः। ॐ सुजनाय नमः। ॐ दीनवत्सलाय नमः। ॐ श्रीमदाकुलमन्नाडचिलकमर्यन्वयप्रदाय नमः। ॐ विद्वत्कन्दाडवंशीयगोपालार्यसुहृन्मणये नमः। ॐ अष्टमूरुग्रामवासिने नमः। ॐ हरिपूजाधुरन्धराय नमः। ॐ तरुणाय नमः। ॐ सत्त्वसम्पन्नाय नमः। ॐ दान्ताय नमः। ॐ सदमलेक्षणाय नमः। ॐ विधुराय नमः। ॐ विनयाधाराय नमः। ॐ मितभाषिणे नमः। ॐ शुचिस्मिताय नमः। ॐ तपस्विने नमः। ॐ धर्मनिर्मग्नाय नमः। ॐ धीराय नमः। ॐ सत्कीर्तिवर्धनाय नमः। ॐ अष्टाक्षरमहामन्त्रजपलब्धात्म संस्कृतये नमः। ॐ श्रीमन्नारायण रामानुज यतिभ्यो नमः। ॐ अस्मद्गुरुभ्यो नमः। ॐ अस्मद्गुरुभ्यो नमः। धूपमाघ्रापयामि। ॐ मूर्धानं दिवो अरतिं पृथिव्या वैश्वानरभृताय जातमग्निं कविगं सम्राजमतिथिञ्जनानामासन्नापात्रं जनयन्त देवाः। ॐ अस्मद्गुरुभ्यो नमः। दीपं सन्दर्शयामि। ॐ उद्दीप्यस्वरातवेदोपद्धं निर्वृतिं मम पशोगुष्कमह्यमावह जीवनं च दिशो दश। ॐ अस्मद्गुरुभ्यो नमः। धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि। ॐ अस्मद्गुरुभ्यो नमः। नैवेद्यं समर्पयामि।